व्यवसायो व्यवस्थानः संस्थानस्तानदो ध्रुवः परब्धे परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः स्थानो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः न्यासकृच्छमशान्तो चिष्मादर्शतः कुम्भो विशुद्धात्मा प्रतिहतः प्रद्युम्नो हितविक्रमः कालनेमिनिहावीरः शौरे शूरजनेश्वरः निलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्यः पूर्वेश्वरवीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् सुधिस्तोतारणप्रियः पूर्णपूरयः पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनः